ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तत् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अच्छसन्धिप्रकरणे भवामः। अस्य प्रकरणस्य 40 पाठाः गतपाठः प्रवृत्तः। तस्मिन् पाठे अस्माभिः तत्र उपसर्गादृधातौ इत्यस्य सूत्रस्य यदुदाहरणम् उपार्च्छति प्रार्थ्यते तस्मिन् उदाहरणे अन्तादिवच्च इति सूत्रस्य प्राप्तिविषये चर्चा क्रियमाणा आसीत्। चर्चा कृता च क्रियमाणा च अस्ति। तत्र योऽयमेकादेशः सः पूर्वस्य अन्तवत् परस्य आदिवत् भवति इति तत्र कश्चन अर्थः अन्तादिवच्च इत्यस्य सूत्रस्य अस्माभिः यः पठितः आसीत् तस्य सूत्रस्य क्रमशः उदाहरणद्वयम् अस्माभिः व्याख्यायां दृष्टम्। तत्र पूर्वस्यान्तवद्भावस्य उदाहरणं तावत् दृष्टम् अस्माभिः क्षीरपेण। तत्र पूर्वस्यान्तवद्भावद्वारा एकाजुत्तरपदेण इत्यनेन सूत्रेण णत्वं भवति। परस्यादिवद्भावस्य उदाहरणं तु खट्वा इति दृष्टं। खट्वा इत्यत्र परस्यादिवद्भावेन खट्वा इत्यस्य आबन्तत्वात् हल्याभ्यो दीर्घात् सुतिस्य पृक्तं हल् इत्यनेन सूत्रेण सोर्लोपः भवति इति च अस्माभिः विषयः दृष्टः। ततः परम् अत्रैव विचारेषु स्थानिवद्भावेन एव तत्र अन्तादिवच्च इत्यनेन उच्यमाना व्यवस्था निर्वाहयितुं शक्यते, निर्वोढुं शक्यते इति तु यः पूर्वपक्षः कश्चन उत्थापितः तस्य पूर्वपक्षस्य अस्माभिः युक्त्या निरासः कृतः। नाम सः न सङ्गतः पक्षः इति तत्र प्रतिपादितम्। एतावान् विषयः अस्माभिः दृष्टः। इदानीं तत्र अग्रे प्रकृते यदुदाहरणं प्रचलति तस्मिन् उदाहरणे यः एकादेशः तत्र पूर्वान्तवद्भावः कथं प्राप्तः भवति, तत्सम्बद्धं च किं कार्यं प्राप्तं भवति इति अस्माभिः अग्रे पठनीयं भवति। एवञ्च 41 पाठस्य आरम्भः अधुना भवति। व्याख्यायाम् अस्माभिः तत्र गतपङ्क्तिः इत्थं पठिता आसीत्। नाम अन्तिमा पङ्क्तिः गतपाठस्य अन्ते या पठिता तत्रैवमुक्तम् अन्तादिवर्णमात्रवृत्तिधर्मानतिदेशात् अयज इन्द्रम् इत्येवं जातीयकेषु सवर्णदीर्घादिकं न भवतीत्यर्थः इति अलमतिविस्तरेण एतावद्विवेचनं। ततः अग्रे इदानीम् आयान्तु। इति रेफस्य इति नाम मूले उक्तं, मूले पश्यन्तु। सूत्रार्थानन्तरं मूले किमुक्तं तत्र दृष्टिं कुर्वन्तु। इति रेफस्य पदान्तत्वे इत्युक्तं खलु। नाम क्व विद्यमानस्य रेफस्य इति चेत् अस्माभिः यदुदाहरणमारब्धं तस्मिन् उदाहरणे एकादेशानन्तरं लब्धः यः रेफः क्वचिदेकत्र अस्माभिः चिन्तनं कर्तुं शक्यते। उपार्च्छति इत्यत्र वा प्रार्थ्यति इत्यत्र वा। उपऋच्छति इत्यत्र वृद्धिरेकादेशो भवति गुणं प्रबाध्य इति वयं जानीमः।
स च एकादेशः वृद्धिः इत्याख्यः पूर्वपरयोः स्थाने भवति इत्यपि अस्माकं काचित् स्पष्टता अस्त्येव। उपार्च्छति इत्यत्र पूर्ववर्णः वर्तते पकारोत्तरवर्ती अकारः। उत्तरवर्णः ऋच्छति इत्यत्र विद्यमानः आद्यः ऋ इति वर्णः। अतः अनयोः उभयोः अपि द्वयोः स्थानिनोः तत्र आर् इति एकादेशो भवति। अयञ्च एकादेशः पूर्वान्तवद्भावमपि प्राप्नोति परादिवद्भावमपि प्राप्नोति। प्रकृते पूर्वान्तवद्भावे प्राप्ते तत्सम्बद्धं कार्यं यत् प्राप्नोति तत्तु अग्रे वक्ष्यते। तर्हि तत्र व्याख्यात्रा उच्यते, पश्यन्तु। उपार्च्छति इत्यत्र आर् इति एकादेशस्य, एवं खलु, आर् इति यः एकादेशः वर्तते तस्य पूर्वान्तवत्वेन, नाम पूर्वस्य अन्तवत्, पूर्वं कः, उप इत्यत्र विद्यमानः अकारः, तस्य अन्तवत् पूर्वान्तवत्वेन रेफस्य पदान्तत्वेन, यतः उप इत्यत्र पकारोत्तरवर्ती यः अकारः सः कस्यचित् पदस्य अन्ते वर्तते, एवं खलु। अतः यतः प्रादिनां पदत्वमपि भवति, गतित्वमपि भवति, क्रियाणां योगे, क्रियाभिः योगे उपसर्गत्वम् अपि भवति इति वयं जानीमः। अतः पूर्वस्य अन्तवत् भावं यदा अयम् एकादेशः आर् इति प्राप्तवान्, तर्हि इदानीम् अस्मिन् एकादेशे विद्यमानः यः रेफः, सः रेफः पदस्य अन्ते लब्धः। नाम उपार् इति एकं पदं जातं, छति इति इदानीं भिन्नं तत्र रूपं वर्तते। इदानीम् उपार्च्छति इत्यत्र तत्र पूर्वान्तवद्भावेन रेफः इदानीम् उपार् इति इत्यस्य पदस्य अन्ते लब्धः वर्तते। तदेव कथयति इति रेफस्य पदान्तत्वे सति किं कथयति, पुनः पश्यन्तु, तां पङ्क्तिं पुनः पठामः। उपार्च्छति इत्यत्र आर् इति एकादेशस्य पूर्वान्तवत्वेन रेफस्य पदान्तत्वे सति, नाम रेफः पदस्य अन्ते लभ्यते, विसर्गे प्राप्ते इति उत्तरेण अन्वयः। नाम तत्र एतद् योजनीयं तत्र क्व इति रेफस्य पदान्तत्वे इति यद् मूले उक्तं, मूले पश्यन्तु, इति यद् मूले उक्तं तस्य एवं रीत्या वाक्यसम्पूर्तिः कर्तव्या। कथं? रेफस्य पदान्तत्वे सति विसर्गे प्राप्ते, केन? यद् उत्तरसूत्रम् अत्र आरप्स्यते तेन, खरवसानयोर्विसर्जनीयः इति तेन उच्यते खलु, यत् पदस्य अन्ते अपि च खरिपरे तत्र विसर्गस्य रेफस्य स्थाने विसर्गः भवति इति खलु उच्यते। अतः पदस्य अन्ते इदानीं यदि लब्धः अयं रेफः, तर्हि पदस्य अन्ते नाम पदस्य अवसानावस्थायाम् इत्यर्थः। अतः खरवसानयोर्विसर्जनीयः इत्यनेन सूत्रेण तत्र विसर्गः स्यात् इति यत् उत्तरे, नाम अग्रे यत् सूत्रमुच्यते तेन सह अस्याः पङ्क्तेः अन्वयः कर्तव्यः। कस्याः पङ्क्तेः? इति रेफस्य पदान्तत्वे प्राप्ते सति इति, अथवा पदान्तत्वे जाते सति। पदान्तत्वं च कथं? पूर्वान्तवद्भावद्वारा इति। अग्रे कथयति, कथं विसर्गप्राप्तिरित्यत आह, नाम एषा विसर्गस्य प्राप्तिः कथं भोः? अतः कथयति, किं कथयति? खरवसानयोर्विसर्जनीयः इति अस्ति अग्रे सूत्रम्। सूत्रे पदद्वयं वर्तते।
खर्च प्रथमं पदं खरवसानयोः इति सप्तमीविभक्तेः द्विवचनं भवति। विसर्जनीयः इति प्रथमाविभक्तेः एकवचनं भवति। खर्च अवसानञ्च खरावसाने तयोः खरवसानयोः इत्येवम् अत्र विग्रहः बोध्यः। एवं खलु। ततः व्याख्याता कथयति, व्याख्यात्रा उच्यते रोरि इत्यतः र इति षष्ठ्यन्तम् अनुवर्तते। एवं किल। तस्मात् रः इति षष्ठ्यन्तस्य पदस्य अनुवर्तनं भवति इत्यर्थः। तच्च पदस्य इति अधिकृतस्य विशेषणम् इति। एवं किल। पदस्य इत्यस्मिन् अधिकारे वर्तते किं खरवसानयोर्विसर्जनीयः त्रिपाद्याः इदं सूत्रम्। एवं किल। येन विधिः इति रेफान्तस्य इति लभ्यते। येन विधिस्तदन्तस्य यत् पदस्य इति अधिकृतं तस्य विशेषणं खलु कः र इति वर्णः। अतः तत्र रेफान्तस्य इति लभ्यते। अग्रे उच्यते व्याख्यानम् एव पश्यन्तु। खरि अवसाने च परतः खरवर्णः परतः भवति यदि तर्हि, अथवा अवसानं परतः भवति यदि तर्हि अवसानं च किम् इति विरामोवसानम् इत्यत्र अस्माभिः विस्तरेण पठितम्। खरि अवसाने च परतः रेफान्तस्य पदस्य, नाम तादृशं किञ्चन पदं यस्य पदस्य अन्ते रेफो भवति, तादृशस्य रेफान्तस्य पदस्य विसर्जनीयः स्यात् इत्यर्थः इति अर्थः भवति। कस्य खरवसानयोर्विसर्जनीयः इति सूत्रस्य। एवं किल। अग्रे उच्यते अलोन्त्यस्य इति अन्त्यस्य भवति। एवं किल। अलोन्त्यस्य इत्यनया परिभाषया अन्त्यस्य एव रेफस्य भवति, नाम समग्रस्य पदस्य न भवति। रेफान्तस्य समग्रस्य पदस्य स्थाने विसर्जनीयो न भवति, अपि तु विसर्गः न भवति, अपि तु रेफान्तं यत् पदं तस्मिन् पदे यः अन्ते वर्तते, कः वर्तते, रेफः एव भवति खलु, तस्य रेफस्य स्थाने विसर्गो भवति इत्यर्थः। एवं खलु। अग्रे कथयति अभावरूपस्य चावसानस्य बुद्धिकृतं परत्वम् इति। एवं किल। नाम अवसानं तु न दृश्यते खलु, अवसानो नाम कश्चन अभावः तत्र। एवं खलु। वर्णानाम् अभावः अवसानसंज्ञः भवति, अथवा तस्य अवसानसंज्ञा भवति इति अस्माभिः पूर्वं पठितमेव अस्ति। अतः अभावरूपस्य च अवसानस्य, नाम अभावरूपं यदवसानं तस्य बुद्धिकृतं परत्वम् अत्र अवगन्तव्यं भवति। नाम बुद्धिकृतं परत्वं कुतः इति चेत् यस्य विद्यमानता एव नास्ति, सत्ता एव नास्ति, तस्य परत्वं कथम् इति खलु प्रश्नः जायते। परन्तु बुद्ध्या परिकल्प्यते अत्र अभावः अस्ति, अवसानम् अस्ति, यत्किमपि नास्ति इति। अतः बुद्ध्या परिकल्प्य एव तत्र अस्माभिः अवसानस्य परत्वं बोध्यं भवति, तावदेव। फलितमाह नाम सूत्रार्थः यः फलति, अथवा यः अस्य सूत्रस्य सूत्रार्थो भवति, तं कथयति। किं कथयति? खरि अवसाने च इति मूले पश्यन्तु। खरि अवसाने च परे रेफस्य, नाम रेफात् परतः यदा खर्वर्णः अथवा अवसानं भवति, अवसानं नाम व्रणानाम् अभावः, रेफस्य विसर्जनीयः स्यात् पदान्ते, नाम रेफस्य स्थाने विसर्गः भवति कदा? पदान्ते, पदान्तत्वे गम्यमाने इत्यर्थः। नाम पदान्ते स्यात् सः रेफः इति अर्थः। एवं खलु। अग्रे किमपि कथ्यते। यदि तु अन्त्यवर्णस्य अवसानसंज्ञा इत्यपि कश्चन पक्षः विरामोवसाने इत्यत्र खलु पठितः अस्माभिः। यदि तु अन्त्यवर्णस्य अवसानसंज्ञा, तदा अवसाने इत्यत्र योजना विरामोवसानम् इत्यत्र उक्ता। नाम तत्र
अन्त्यः यः वर्णः तस्य एव अवसानसंज्ञा इति यदि कथयामः तर्हि तत्र कथं सङ्गतिः? तर्हि तत्र विरामोऽवसानम् इति सूत्रपठनसमये तत्र सः प्रथमः पक्षः आसीत्। तत्र भवन्तः स्मरेयुः यदि तत्र उक्तं एतेनैव व्याख्यात्रा एव तत्र तस्मिन् पक्षे अपि समन्वयनं कृतं। किं नाम तत्र प्रथमः पक्षः यः उपस्थापितः आसीत् नाम अवसाने यः वर्णः नाम अन्ते यः वर्णः तस्यैव अवसानसंज्ञा इति यदि कथयामः तर्हि खरवसानयोः इत्यत्र खरिपरतः रेफस्य विसर्गः, अवसाने तु रेफे स्थानिनि नाम अवसाने विद्यमानः यः रेफः तस्मिन् स्थानिनि सति तस्य रेफस्य स्थाने विसर्गः भवति इति कश्चन पक्षः विरामोऽवसानम् इत्यत्र चर्चितः। यदि भवन्तः विरामोऽवसानम् इत्यत्र विद्यमानायां व्याख्यानायां पूर्णतया स्पष्टतां न प्राप्तवन्तस्तदा संज्ञाप्रकरणपठनवेलायां तदा इदानीं पुनः तत्र गत्वा विरामोऽवसानम् इत्यस्य व्याख्यां सूक्ष्मतया पठित्वा अत्रत्यञ्च प्रसङ्गं पठित्वा पौर्वापर्यं ज्ञात्वा अस्मिन् अत्र प्रकृते उदाहरणे सङ्गतिं कर्तुं शक्नुमः। विषयः विस्तरेण ज्ञातो भविष्यति। भवतु एवं तर्हि अग्रे किं कथयति इति विसर्ग इति अग्रे आयान्तु। मूले उक्तम् इति विसर्गे प्राप्ते अर्थात् उपार्थ्यति इत्यादौ अग्रे कथयति उपार्थ्यति इत्यादौ इत्यादिशब्देन प्रार्थ्यति इत्यभिग्राह्यम् इति अर्थः। उपार्थ्यति इत्यादौ अनेन विसर्गे प्राप्ते अनेन केन नाम खरवसानयोर्विसर्जनीयः कुतः यतः पदस्य अन्ते खलु एषः रेफः प्राप्तः अवसाने वर्तते अथवा अवसानं ततः परतः वर्तते इति अर्थम् आदाय यतः ततः परतः खर् छति इत्यस्य चकारः खर् प्रत्याहारे अन्तर्भवति यदि तर्हि खरिपरतः अपि अत्र विसर्गस्य प्राप्तिः भवति कारणद्वयेन। तत्र विरामोऽवसानम् इत्यत्र अवसाने पदस्य अन्ते यः वर्णः वर्तते तस्य अवसानसंज्ञा भवति इति पक्षमादाय खरिपरतः खपच्छठः च्यटतव इति चकारः छति इत्यत्र चकारोऽपि खलु वर्तते मध्ये खरपरकत्वं मत्वापि अस्य रेफस्य स्थाने विसर्गः प्राप्तो भवति। प्रकारद्वयेन विसर्गः प्राप्तो भवति। अवसानम् अपि अस्ति इति पूर्णतया वक्तुं न शक्नुयामः यतः अत्र पदान्तत्वं वर्तते ततः परं वाक्यपरिसमाप्तिः अथवा वर्णानाम् अभावः तु न दृश्यते खलु। छति इत्यादयः वर्णाः अग्रे सन्ति एव। अतः खरपरकत्वात् अथवा अन्त्यः वर्णः अवसानसंज्ञकः इति अर्थाश्रयणाच्च प्रकृते रेफस्य विसर्गत्वं प्राप्नोति रेफस्य पदान्तत्वात्। अतः उपारुच्छति प्रारुच्छति इत्यत्र खरवसानयोर्विसर्जनीयः इत्यनेन विसर्गः प्राप्तो भवति। परन्तु यद्यत्र विसर्गः स्यात् प्राप्तः तर्हि तु उपाहच्छति प्राहच्छति इत्येवम् अनिष्टरूपद्वयं लभ्येत। रूपं तु उपार्थ्यति इत्येव अपेक्षितं, प्रार्थ्यति इत्येव च अपेक्षितम्। उपाहच्छति प्राहच्छति इत्येवं रूपाणि नापेक्षितानि, तत् स्मर्तव्यम्। एवं किल। परन्तु पूर्वान्तवद्भावेन विसर्गत्वं प्राप्तं खलु वर्तते, कथं तस्य निवारणम्? यद्यपि खरवसानयोर्विसर्जनीयः उपार्थ्यति प्रार्थ्यति इति प्राप्तिर्न भवति, परन्तु पूर्वान्तवद्भावप्राप्तिद्वारा खरवसानयोर्विसर्जनीयः इति सूत्रमपि
प्रकृते उपार् प्रार् इत्यत्र रेफस्य विसर्गं कर्तुं प्राप्तिम् आवहत् अस्ति। युक्त्या निवृत्तिः करिष्यते। अत्र यद्यपि पूर्वान्तवद्भावेन प्राप्तस्य रेफस्य विसर्गस्य निवारणाय सूत्रं विशिष्य किमपि नोक्तं, परन्तु आचार्यस्य स्वीयः एव कश्चन व्यवहारः अत्र भवति कारणं येन प्रकृते पूर्वान्तवद्भावेन लब्धः पदान्ते यः रेफः तस्य विसर्गः न भवति इति खलु। तदेव कथयति उपार्च्छति इत्यादौ अनेन विसर्गे प्राप्ते तत्परिहार उच्यते इत्यर्थः। मूले उक्तं खलु इति विसर्गे प्राप्ते नाम विसर्गः प्राप्तः, सोऽयं विसर्गः नापेक्षितः, अतस्तस्य परिहारो भवति अत्र अग्रिमेण विवरणेन। कथयति अन्तवदिति। उपरि पश्यन्तु, मूले पश्यन्तु। अन्तवद्भावेन पदान्तरेफस्य न विसर्गः इति व्याख्यायाम् आगच्छन्तु। अन्तवत्वेन पदान्तत्वं प्राप्तस्य रेफस्य विसर्गो न भवति इत्यर्थः। एवं खलु। नाम पूर्वान्तवद्भावेन रेफः यः लब्धः पदान्ते तस्य पदान्ते विद्यमानस्य रेफस्य खरवसानयोर्विसर्जनीयः इत्यनेन सूत्रेण विसर्गो न भवति इति। एवं खलु। किं भोः, एवं वचनेन एव विसर्गो न भवति इति वयम् अङ्गीकुर्मः वा? तत्र प्रमाणं किमपि स्यात् खलु। तदेव अग्रे व्याख्याता पृच्छति। कुत इत्यतः नाम कथं न भवति इत्यतः कथयति, समाधानमपि कथयति। किं कथयति? उभयथरक्षु कर्तरिचर्षिदेवतयोः इत्यादिनिर्देशात् इति व्याख्यातारं पश्यन्तु। उभयथरक्ष्विति अन्यथा तत्रापि विसर्गनिर्देशः स्यादिति भावः इति एतां पङ्क्तिं बोधयामि। नाम उभयथरक्षु इति किञ्चन सूत्रं वर्तते। अवधानेन शृण्वन्तु, अतीव सरलम् अस्ति। अष्टमाध्यायस्य द्वितीयपादस्य अष्टमं सूत्रं किम्? उभयथरक्षु इति। एवं किल? तस्य पदच्छेदः उभयथा ऋक्षु रि रि अयु ऋ ऋक्षु उभयथा ऋक्षु। तत्र उभयथा ऋक्षु इत्यनयोः पदयोः किञ्चन सन्धिकार्यं जातं भवति, अतः उभयथरक्षु इति श्रूयते। तत्र कयोः वर्णयोः कः आदेशः भवति इति चेत् उभयथा इत्यत्र विद्यमानः आ इति वर्णः, ऋक्षु इत्यत्र विद्यमानः ऋ इति वर्णश्च, अनयोः आकार ऋकारयोः स्थाने आदुगुणः इत्यनेन सूत्रेण गुण एकादेशो भवति। सचरपरः सन् उरणर्परः इत्यनेन सूत्रेण अर् इति लभ्यते। एवं खलु। उभयथ अर् क्षु मेलनेन उभयथर्क्षुः इति उभयथर्क्षुः इति प्रयोगः सिद्ध्यति इति सूत्रमेव अस्ति। सूत्रस्य अर्थः कः इत्यादि तु सर्वम् अत्र न विचार्यते, परन्तु तत्र अर्थकरणं तु यत्र इदं सूत्रमागमिष्यति तत्र द्रक्ष्यामः। सद्यस्तु अस्माकं प्रयोजनं किम्? अस्माभिः एतद् निर्देशम् आदाय, पाणिनेः इदं वचनम् आदाय तत्र पूर्वान्तवद्भावेन पदान्ते विद्यमानस्य विसर्गस्य प्राप्तः, पदान्ते विद्यमानस्य रेफस्य प्राप्तः यः विसर्गः तस्य निवारणं वक्तव्यम् अस्ति। एवं खलु। अतः आयान्तु तत्रैव उभयथ अर् क्षुः। कोऽयमेकादेशः? अर् इति एकादेशः।
कयोः स्थाने भवति? उभयथा इत्यस्य आ, ऋक्षु इत्यस्य च ऋ, आ ऋ अनयोः स्थाने भवति। योऽयमेकादेशः सः पूर्वस्य अन्तवत्। पूर्वः कः? आ, तस्य अन्तवत्। नाम अयम् अर् इति एकादेशः पूर्वस्य अन्तवत् सञ्जातः। पूर्वान्तवद्भावेन इदानीम् एष एकादेशः यः वर्तते अरु, तत्र च विद्यते यः रेफः, सः रेफः पदान्तः जातः, पदस्य अन्ते लब्धः। पदस्य अन्ते लब्धः इति चेत् तत्र तस्य अपि खरवसानयोर्विसर्जनीयः इत्यनेन सूत्रेण विसर्गः खलु स्यात्। विसर्गः यदि स्यात् तर्हि सूत्रकारः कथम् उभयथरक्षुः, क्षुः विसर्गः नास्ति, अन्ते विसर्गः नास्ति, क्षन्तव्यः, उभयथरक्षु सप्तमी विभक्तेः एकवचने भवति ऋक्षु इति ऋच् शब्दस्य। अस्तु, तर्हि उभयथर् इत्यत्र अर् इति रेफस्य पदान्तत्वात् विसर्गः यदि प्राप्तः तर्हि कुतो न सूत्रकारेण उभयथः क्षु इति सूत्रं लिख्यते। सः तु रेफं तथैव पठति, उभयथरक्षु इति पठति, एवं किल? अतः एतेनैव आचार्यस्य व्यवहारेण ज्ञायते यत् आचार्यस्य सूत्रकारस्य तत्र पूर्वान्तवद्भावेन प्राप्तः यः वर्तते रेफस्य स्थाने विसर्गः, सः न भवति। अन्यत्र तु भवति, परन्तु पूर्वान्तवद्भावेन पदान्तः रेफः यः प्राप्तः लब्धः वर्तते, तस्य स्थाने यः विसर्गः प्राप्तः तस्य सः विसर्गो न भवति, तस्य रेफस्य स्थाने विसर्गो न भवति। आचार्यस्य व्यवहारः प्रमाणम् अस्ति। यदि पदान्ते विद्यमानस्य पूर्वान्तवद्भावेन पदान्ते लब्धस्य रेफस्य स्थाने अपि विसर्गः यदि इष्टः स्यात् सूत्रकारेण, तर्हि उभयथरक्षु इति प्रयोगं न करोति स्म, उभयथः क्षु इति प्रयोगं करोति स्म, परन्तु तेन तत्र तथा न क्रियते, रेफः तथैव पठ्यते। अतः तस्य निर्देशबलात्, तस्य एतादृशव्यवहारप्रामाण्यायेन वयमपि उपार्च्छति प्रार्थ्यते इत्यत्र प्राप्तं पदान्तरेफस्य स्थाने विसर्गं वारयामः, न भवति तत् इति आचार्यस्य एकः निर्देशः उभयथरक्षु इति एकं प्रमाणं भवति। एकत्रैव न, अन्यत्रापि तेन एतादृशः विसर्गाभावः पूर्वान्तवद्भावे सत्यपि कृतः वर्तते। किं तत् स्थानम्? अग्रे पश्यन्तु, कर्तरि चर्षि देवतयोः मूले पश्यन्तु। तृतीयाध्यायः वर्तते, द्वितीयः पादः वर्तते, षडशीत्यधिकशततमं सूत्रं वर्तते, 186। किं? कर्तरि चर्षि देवतयोः इति। तत्र यत्र अवधानं कर्तव्यं तत्रैव कुर्मः। च ऋषिदेवतयोः इत्यस्ति। च ऋषिदेवतयोः इत्यत्र गुणो भवति। केन? यथा कृष्णऋद्धिः एवमेव अत्रापि च ऋषि चर्षि, एवं खलु? च सूत्रस्य पदच्छेदः समग्रस्य एवं भवति, कर्तरि च ऋषिदेवतयोः, परन्तु तत्र च ऋषि इत्यनयोः गुणो भवति। चर्षिदेवता, कर्तरि चर्षिदेवतयोः इत्येवं गुणो भवति, एवं किल? अतः अत्र सैव रीतिः, यथा विचारः उभयथरक्षु इत्यत्र कृतः तद्वदत्रापि अकार ऋकारयोः स्थाने अर् इति गुणः विधीयते, स च एकादेशः गुण इत्याख्यः। सः पूर्वस्य अन्तवद्भावं प्राप्नोति। पूर्वः वर्तते चकारोत्तरवर्ती अकारः, स च कस्यचित् पदस्य अन्ते वर्तते।
अतः तस्य स्थाने विसर्गः प्राप्तः भवति खरपदानयोः विसर्जनीयः इत्यनेन। एवं खलु? तथापि आचार्येण सः विसर्गः न व्यवह्रियते। कर्तिच्यः षिदेवतयोः इति न प्रयुज्यते, परन्तु कर्तरिचर्षिदेवतयोः इत्येव प्रयुज्यते। अतः आचार्यस्य इदमपि निर्देशान्तरम् अस्माकं कृते प्रमाणं भवति यत् पूर्वान्तवद्भावेन पदस्य अन्ते लब्धः यः रेफः तस्य स्थाने विसर्गो न भवति। अतः उपार्च्छति प्रार्च्छति इत्येवम् एव रूपाणि प्रयोक्तव्यानि। उपाहच्छति प्राहच्छति इत्येवं तु अनिष्टानि क्षन्तव्यः, प्रयोगशब्दः पुल्लिङ्गे। इत्येवम् अनिष्टाः प्रयोगास्तु न प्रयोक्तव्याः इति। समीचीनम्। इत्यादिनिर्देशात् इत्युक्तं मूले, तस्य अयम् आशयः। व्याख्यायामपि उक्तम्, अन्यथा तत्रापि विसर्गनिर्देशः स्यात्। नाम सूत्रकारेण प्रयुक्तेषु सूत्रेषु उभयधृक्षु कर्तृचर्षिदैवतयोः इत्यादिष्वपि विसर्गस्य एव निर्देशः स्यादिति भावः। नाम एवम् अर्थः वर्तते मूले अत्र उक्तायाः पङ्क्तेः कौमुद्याम् इति कश्चन विशेषः अत्र प्रतिपादितः। एतद् विशेषव्याजेन एव नाम तदेव उपसर्गाद्धातु इति सूत्रव्याजेन एव महती काचित् व्यवस्था अन्दादिवच्च इति अस्माकं कृते बोधिता। अपि च खरवसानयोर्विसर्जनीयः इति अग्रिमेषु प्रकरणेषु तत्र पदे पदे यस्य सूत्रस्य अपेक्षा भविष्यति तत् सूत्रमपि अस्माकं कृते बोधितम् इति कश्चन विशिष्टः विचारः सम्पन्नः। परन्तु उपसर्गादृधातौ इति सूत्रस्थः कश्चन विशिष्टः विचारः अस्ति अधुना इतोपि अवशिष्टः। तत्र कश्चन विशेषः अग्रे वक्ष्यते। तस्य विशेषस्य उपसर्गाद्वृधातौ इत्यत्र यः विशेषः वक्ष्यते तस्य विशेषस्य सम्यक्तया अवगमनाय व्याख्यात्रा या अवतरणिका अस्ति कथ्यमाना सा अवतरणिका अस्माभिः अत्र अस्ति द्रष्टव्या। कथयति, नन्वत्र धाताविति व्यर्थम् एवं आरम्भं करोति। व्याख्यातॄणाम् एषा शैली भवति। क्व उपसर्गाद्धृतिधातौ इति सूत्रे अवधानेन पश्यन्तु। धातौ इति खलु पठितं सप्तम्यन्तं। कस्य विशेषणं? विशेष्यं ऋति इत्यस्य विशेषणं। नाम कीदृशे धातौ परतः यः धातुः ऋकारादिः भवति, नाम ऋ वर्णः यस्य आरम्भे तादृशः धातुः अपेक्षितः इति खलु उच्यते। तत्र उच्यते धातौ इति वृथा पठितं गौरवभूतम् अस्ति, अपेक्षा एव नास्ति भोः। कुतः अत्र शङ्का जायेत सामान्यतया मनसि। यदि धातौ इति ग्रहणं न क्रियेत तर्हि यः सूत्रार्थः कृतः कः? अवर्णान्तात् उपसर्गात् ऋकारादौ धातौ परे इति यः सूत्रार्थः कृतः सः सूत्रार्थः कथं सङ्गतः स्यात्? ऋकारादौ धातु इति अर्थः कुतः स्यात् इति चेत् सः अर्थः लभ्यते। कथं लभ्यते तत् कथयति अग्रे व्याख्याता कथयति। पठन्तु अग्रे पश्यन्तु। उपसर्गग्रहणादेव धातौ इत्यस्य सिद्धेः। उपसर्गग्रहणादेव धातौ इति लभ्यते खलु। उपसर्गः कदा याति? उपसर्गः नाम कश्चन प्रादिः उपसर्गत्वं कदा भजते?
यदा कयाचित् क्रियया योगो भवति, एवं वा न वा? क्रिया च अत्र का वर्तते? कापि भवितुमर्हति। क्रिया नाम कश्चन धातुः, धातुनैव खलु क्रिया बोध्यते। तर्हि उपसर्ग इति नामग्रहणेनैव क्रियायाः उपस्थितिः भवति। क्रिया यदि नास्ति तर्हि उपसर्गत्वम् उत्पन्नम् अथवा उपसर्गः उत्पन्नः एव भवितुं नार्हति। अतः उपसर्गग्रहणसामर्थ्यादेव धातोः अपि स्पष्टता जायते। अतः सूत्रे धातौ इति ग्रहणं न कर्तव्यं। तदेव कथयति व्याख्याता अग्रे पश्यन्तु। क्रियायोगे सत्येव उपसर्गसंज्ञा विधानात् इति। क्रियायोगे सत्येव उपसर्गसंज्ञा सम्पद्यते। क्रियायोगः नाम धातुयोग, धातुनैव खलु क्रिया गम्यते, एवं किल। उपसर्गसंज्ञा विधान नाम उपसर्गसंज्ञा क्रियया योगे सत्येव भवति। क्रिया च धातुं विना नैव ज्ञायते, एवं खलु। अथ धातौ इति सूत्रे यद्गृहीतं तद्व्यर्थम्। तद्विनापि धातोः इति अर्थः उपस्थितः भवत्येव। अतः नास्ति तत्र अपेक्षा धातौ इत्यस्य ग्रहणस्य इति। तथापि धातौ इति ग्रहणं यद् कृतं तद् व्यर्थं नास्ति। तद् अतिरिक्तं वचनं कृत्वा सूत्रकारेण किमपि तत्र वक्तुम् अभीष्टं वर्तते। तच्च किं वक्तुम् इच्छति तद्वयम् अग्रे द्रक्ष्यामः। आदौ केचन विचाराः अत्र इतोपि सन्ति, तान् पश्यामः। न च उपगत ऋकार उपर्कार। कश्चन प्रयोगः कः? उपगत ऋकार उपर्कार इत्यत्र क्रियायोगस्य सत्वात् उपसर्गत्वाच्च वृद्धिप्राप्तौ तन्निवृत्त्यर्थम् इह धातुग्रहणम् इति वाच्यम्। एवं खलु, एवं खलु। कश्चन नाम पूर्वपक्षी अत्र समर्थयते। किं समर्थयते? धातौ उपसर्गाद्वृतधातौ इत्यस्मिन् सूत्रे धातौ इति यद्ग्रहणं कृतं तस्य धातौ इति पदग्रहणस्य तत्र चारितार्थ्यं प्रतिपादयन् अस्ति। परन्तु तस्य निरासः अग्रे करिष्यते। वस्तुतः अत्र धातौ इति ग्रहणं नापेक्षितमेव। उपसर्गादित्यनेनैव तत्र धातोः इत्यस्यापि धातौ इत्यस्य पदस्यापि आक्षेपो भवति, नाम आक्षेपात् अर्थः लभ्यते इत्यर्थः। पुनः पश्यन्तु। उपऋकार इत्यत्र उपऋकार इत्यत्र गुणः खलु भवति। उपर्कार इत्यत्र क्रियायोगस्य सत्वात् उपसर्गत्वाच्च खलु वृद्धिप्राप्तौ नाम क्रियायोगः वर्तते। क्रिया का वर्तते? तत्र गत उपगत ऋकार इत्यत्र विग्रहे, लौकिकविग्रहे उपगत इत्यत्र काचित् क्रिया दृश्यते। क्रियायोगस्य सत्वात् उपसर्गत्वाच्च, एवं खलु। उप इत्यस्य उपसर्गत्वं सम्पन्नं। वृद्धिप्राप्तौ नाम वृद्धिः प्राप्ता भवति। क्व? उप ऋकार इत्यनयोः मध्ये उपगतार्थे उप इति प्रयुक्तः अस्ति। लौकिकविग्रहे तु उपगतः ऋकारः इत्येव भवति, परन्तु तत्र अलौकिकविग्रहे तु उपऋकार इत्येव उपयुज्यते। यतः प्रगतः आचार्यः प्राचार्यः तद्वत् अत्रापि उपगतः ऋकारः उपर्कारः इति श्रूयते। तत्र प्रगतः आचार्यः इति विग्रहः यथा क्रियते तत्र गत इति शब्दः समासेन श्रूयते, परन्तु तस्मिन् अर्थे तत्र सः प्रादिः प्रयुक्तः भवति। अत्रापि उपगतार्थे प्रादिः उप इति प्रयुक्तः भवति। अतः लौकिकविग्रहे तु उपगत इत्यत्र गत इत्यस्य श्रवणं भवति, समस्तपदे तु श्रवणं न भवति, एवं खलु। अतः
उपगतऋकार उपर्कार इत्यत्र कथयति क्रियायोगस्य सत्त्वात् नाम क्रियायोगः वर्तते खलु विग्रहवेलायां गत इति क्रिया श्रूयते तत् क्रियायोगसत्त्वात् नाम तस्याः क्रियायाः तत्र विद्यमानत्वात् उप इत्यस्य उपसर्गत्वं भवति अतः उपसर्गात् दृधातौ इत्यनेन वृद्धिः प्राप्ता भवति वृद्धिः प्राप्ता यदि स्यात् तर्हि उपर्कार इति गुणयुक्तः प्रयोगः यः इष्टः सः न लभ्येत परन्तु वृद्धियुक्तः प्रयोगः उपार्कार यथा उपार्च्छति प्रार्च्छति इति लब्धं खलु उपार्कार इति प्रयोगः लभ्येत इष्टस्तु उपर्कार इत्येव उपार्कार इति तु अनिष्टः प्रयोगः एवं खलु तर्हि तत्र उच्यते क्रियायोगस्य सत्त्वात् उपसर्गत्वाच्च वृद्धिप्राप्तौ नाम वृद्धिः प्राप्ता भवति तन्निवृत्त्यर्थम् इह धातुग्रहणम् इति वाच्यम् इति न च वाच्यं न च इत्यतः आरम्भः जातः अस्ति अतः अत्र उपऋकार इत्यत्र वृद्धिः निवारणीया तदर्थं प्रकृते धातौ इति ग्रहणं कृतम् उपऋकार इत्यत्र ऋकारः इति धातुर्नास्ति अतः प्रकृते वृद्धिः न भवतु एतदर्थं धातौ इति ग्रहणम् उपसर्गाद्धातौ इति सूत्रे कर्तव्यम् इति पूर्वपक्षिणा भवता यदुच्यमानं वर्तते तन्न वक्तव्यं भोः इतोपि अग्रे किञ्चित् चिन्तनीयम् इति पूर्वपक्षिणा कश्चन धातौ इति पदस्य समर्थनम् अत्र कृतं केनचन पूर्वपक्षिणा तस्य निवृत्तिः अग्रे क्रियते तथा भवता एतत् सत्यं सम्यक् पक्षः उत्थापितः परन्तु तथा नास्ति समग्रः सिद्धान्तः तत्र ज्ञातव्यः कथयति अग्रे पश्यन्तु यत्क्रियायुक्ताः प्रादयः तं प्रत्येव गत्युपसर्गसंज्ञाः इत्युच्यते नाम प्रादयः यत्क्रियायुक्ताः भवन्ति यया क्रियया युक्ताः भवन्ति तं प्रत्येव तेषां प्रादिनां गत्युपसर्गसंज्ञाः भवन्ति इति काचित् परिभाषा पठिष्यते अग्रे यत्क्रियायुक्ताः प्रादयः तं प्रत्येव गत्युपसर्गसंज्ञाः इति परिभाषया गम्यमानक्रियां प्रत्येव उपसर्गत्वात् प्रकृते च ऋकारादिनिमित्तकोपसर्गत्वस्य एव विवक्षितत्वात् इत्याशङ्क्याः इति नाम किं पश्यन्तु नाम गम्यमानगमनक्रियां प्रत्येव नाम गमनक्रिया या वर्तते नाम अत्र प्रसङ्गानुरोधेन या गम्यमाना क्रिया नाम अवगम्यमाना या गमनक्रिया वर्तते उपगतः ऋकारः इति गतः इत्यनेन गमनक्रिया खलु दृश्यमाना वर्तते अतः तां प्रत्येव उपसर्गसत्त्वात् नाम तां प्रत्येव उपसर्गत्वं भवति कस्य तस्य प्रादेः प्रकृते च कथयति प्रकृते च ऋकारादिनिमित्तकोपसर्गत्वस्य एव विवक्षितत्वात् नाम प्रकृते तु ऋकारादिः यः धातुः वर्तते प्रकृते नाम क्व उपसर्गात् दृधातौ इत्यस्मिन् सूत्रे ऋकारादिः यः धातुः वर्तते तन्निमित्तकोपसर्गत्वम् एव विवक्षितं वर्तते इति प्रकृत उदाहरणे यद् उदाहरणमत्र वर्तते उपगतऋकारः अत्र ऋकारः न क्रिया गतः इति क्रिया वर्तते या गम्यमाना नाम प्रसङ्गवशात् अथवा लौकिकविग्रहात् या अवगम्यमाना प्रक्रिया वर्तते अवगम्यमाना या क्रिया वर्तते तां क्रियां प्रति एव उप इत्यस्य उपसर्गत्वं वर्तते ऋकार इति एतत् प्रति तु उप इत्यस्य उपसर्गत्वं नास्ति ऋकार इति शब्दं प्रति उप इत्यस्य उपसर्गत्वं नास्ति इति कृत्वा उपसर्गाद्धातौ इत्यस्य तत्र प्रवृत्तिर्न भवति अतः भवता यदुक्तं यत् उपगतऋकार इत्यादिषु धातौ इत्यस्य पदस्य अपेक्षा वर्तते तदसङ्गतं कुतः यत्क्रियायुक्ताः प्रादयः तं प्रत्येव गत्युपसर्गसंज्ञाः उपगतः ऋकारः इत्यत्र गत इति क्रियां प्रति एव इत्यस्य उपसर्गत्वं ऋकार इति ऋकारादिभिन्नं शब्दं प्रति उप इत्यस्य उपसर्गत्वं नैव अस्ति अतः अत्र वृद्धिरेव न प्राप्नोति भोः तस्याः अप्राप्तायाः वृद्धेः निवृत्त्यर्थं तर्हि धातौ इति ग्रहणमपि कुतः धातौ इति ग्रहणं
नैव कर्तव्यम् इत्युच्यते। एवं किल? अत धातु इति ग्रहणं व्यर्थम् इत्याशङ्क्याः किमाः उपसर्गेण एव इत्यादिना। मूले पश्यन्तु। उपसर्गेण एव धातोः आक्षेपे सिद्धे। नाम उपसर्गद्वारैव तत्र धातुः लभ्यते खलु। अतः उपसर्गात् रिति एतावदेव सूत्रं कर्तव्यम्। उपसर्गाद् धातु इति गौरवं न कर्तव्यं, तथापि सूत्रकारेण गौरवं कृतं। किमर्थं? तत्र वक्ष्यते, समाधानं वक्ष्यते। सूत्रकारस्य एकमपि वचनं व्यर्थं न। स जानाति यद्धातौः इति पदस्य पाठः न क्रियते चेदपि उपसर्गादृति एतावदुच्यते सत्यपि धात्वर्थः उपलब्धः भविष्यति। ऋकारादौ धातौ इत्यर्थः उपलब्धः भविष्यति। तथापि सः धातौ इत्यस्य पदस्य ग्रहणं कृतवान् इति चेत् तत्र विशिष्टः सिद्धान्तः तेन कश्चन ज्ञापयितुम् इष्यते। एवं खलु? व्याख्यायामादौ पश्यन्तु। उपसर्गेण एव इत्यादिना अग्रे कथयति। उपसर्गग्रहणेन एव धातोः आक्षेपे। आक्षेपे नाम आक्षेप इत्यस्य अर्थं कथयति अग्रे। अन्यथा अनुपपत्तिरूपार्थापत्तितः लाभे सति इत्यर्थः। अन्यथा अनुपपत्तिरूपार्था या आपत्तिः वर्तते, आपत्तिः नाम सम्प्राप्तिः वर्तते अर्थस्य। एवं खलु? तादृश अन्यथा अनुपपत्तिरूपार्थापत्तितः लाभे सति। कस्य लाभे सति? धातौ इत्यस्य लाभे सति। नाम अर्थापत्तिः अत्र वर्तते। नाम अर्थस्य आपत्तिः, अर्थापत्तिः। आपत्तिः नाम प्राप्तिः, आसमन्तात् प्राप्तिः। एवं खलु? नाम साक्षात् धातौ इति न पठितः पदं तत्र न पठितं, तर्हि तस्य अन्यथा तु अनुपपत्तिः जायते, नाम उपपत्तिर्न जायते। अन्यथा नाम साक्षात् तत्र न दृश्यते खलु इति कृत्वा। एवं खलु? परन्तु अर्थापत्त्या अत्र धातौ इत्यर्थः लभ्यते। अर्थापत्तिः नाम तदेव प्रसङ्गानुरोधेन उपसर्गसहकारेण च प्रकृते धातौ इति अर्थः लभ्यते उपसर्गपदग्रहणं द्वारा इति अर्थः आक्षेपशब्दस्य विशिष्टया भाषया उक्तः व्याख्यात्र। एवं खलु? अग्रे कथयति। पुनः धातौ इति वचनं पुनर्विधानार्थम् इत्यर्थः। नाम धातौ इति लब्धमेव खलु अर्थापत्या। नाम उपसर्गग्रहणेन एव धातौ इति ग्रहणं धातौ इत्यर्थः उपलब्धः एव भवति खलु। धातौ इत्यर्थः उपलब्धः एव भवति इति कृत्वा तत्र नाम पुनः धातौ ग्रहणं तर्हि किमर्थम् इति चेत् तद् कथयति व्याख्यातः। धातौ इति वचनं पुनर्विधानार्थम् इत्यर्थः। कथयति किं पुनर्विधानलाभः इत्यतः नाम पुनः किं विधातव्यं, क्षन्तव्यः, कथं पुनर्विधानलाभः इत्यतः नाम पुनः अस्याः एव वृद्धेः विधानं कर्तव्यं धातौ इति ग्रहणसामर्थ्यात्। तत् कथं भवति भोः? इतोपि सरलं विषयं कथयामि, सरलतया कथयामि। धातौ इति उपसर्गेणैव सिद्धं खलु, तथापि धातौ इति पदं यत् पठ्यते सूत्रे तद् उपसर्गादृधातौ इत्यनेन या वृद्धिः विधीयमाना वर्तते सा एकवारम् इतोपि विहिता भवतु, पुनः विहिता भवतु इति। किं भोः, किं प्रयुक्तेषु उदाहरणेषु एकवारं वृद्धिविधानं पर्याप्तं नास्ति वा इत्येतत् सत्यं। तेषु उदाहरणेषु एकवारमेव वृद्धिः पर्याप्ता, परन्तु क्वचिदन्यत्र अपेक्षितेषु उदाहरणेषु
कस्याश्चित् अन्यस्याः विधानस्य प्राप्तेः वारणाय इयं पुनः वृद्धिः अपेक्षिता। ते अन्ये प्रयोगाः के तत्तु अग्रे ज्ञास्यते। परन्तु पुनः वृद्धेः विधानं धातौ इति ग्रहणसामर्थ्यात् कथं भविष्यति तत्र का युक्तिः तत्र उच्यते। योगविभागेनेति तद्योगविभागेन सिद्ध्यति भोः इत्युच्यते। मूले पश्यन्तु। उपसर्गेणैव धातोः आक्षेपे सिद्धे धातौ इति योगविभागेन पुनर्वृद्धिविधानार्थम् इति, नाम पुनः वृद्धिः अत्र विधीयते इत्यर्थः। योगविभागः क्रियते। योगविभागश्च इष्टसिद्धिपरकः इति अस्माभिः ज्ञायते एव। कथयति योगः नाम किं तद् मूले व्याख्यायां पश्यन्तु। योगशब्दः सूत्रशब्दपर्यायः इति। योगशब्देन अस्माभिः किं बोध्यं? सूत्रं बोध्यं। सूत्र इति शब्दस्य अवगमनं व्याकरणशास्त्रे योगशब्दस्य अर्थः सूत्रम् इति। तर्हि मूलपङ्क्तौ योगविभागेन नाम सूत्रविभागेन। सूत्रं किम् अस्ति? उपसर्गाद्धृतिधातौ इति सूत्रम् अस्ति। तस्य विभागं कुर्मः, नाम सूत्रद्वयं कुर्मः इत्यर्थः। तत्र उपसर्गाद्धृति इति एकं सूत्रं कर्तव्यं, तदेव व्याख्यायां कथयति। उपसर्गाद्धृति इति धातौ इति च द्वितीयं सूत्रं किं कर्तव्यं? धातौ इति सूत्रं विभज्यते, नाम एवं रीत्या सूत्रं विभज्यते, एवं खलु। तर्हि सूत्रद्वयं लब्धम्। उपसर्गाद्धृति इति एकं सूत्रं, धातौ इति एकं सूत्रं। तर्हि तत्र प्रथमस्य सूत्रस्य कः अर्थः तद् कथयन् अस्ति व्याख्याता। पश्यन्तु। तत्र उपसर्गाद्धृति पूर्वसूत्रे धातौ इति अर्थाल्लभ्यमादाय उक्तार्थलाभः, नाम धातु इति अर्थः उपसर्गग्रहणसामर्थ्यादेव पूर्वस्मिन् सूत्रे लप्स्यते, एवं खलु। तर्हि सूत्रार्थः स एव लप्स्यते। कः? तत्र अवर्णान्तादुपसर्गात् ऋकारादौ धातौ परतः पूर्वपरयोः स्थाने वृद्धिरेकादेशो भवति इति प्रथमस्य सूत्रस्य उपसर्गाद्धृति इत्यस्य अर्थः लप्स्यते। द्वितीयं सूत्रं धातौ इति। तत्र कथयति धातौ इत्युत्तरसूत्रे अपि उपसर्गाद्धृति इति पूर्वसूत्रम् अनुवर्तते, एवं किल। तत्र पूर्वस्मात् सूत्रात् धातौ इति अनुवर्तते, क्षन्तव्य, धातौ इति द्वितीये सूत्रे उपसर्गाद्धृति समग्रमपि प्राक्तनं सूत्रम् अनुवृत्तं भविष्यति। अग्रे कथयति तथा च पूर्वसूत्रसमानार्थकम् एतत् सूत्रं सम्पद्यते इति पुनर्विधानलाभः इत्यर्थः। तर्हि प्रथमस्य सूत्रस्य कस्य? उपसर्गाद्धृति इत्यस्य प्रथमस्य सूत्रस्य यः अर्थः स एव अर्थः द्वितीयस्य धातौ इत्यस्यापि उपलब्धः भविष्यति। समानः एव अर्थः पुनः लप्स्यते, पुनः वृद्धिविधानं लप्स्यते, पुनः वृद्धिविधानम् अस्माकं सविधे भविष्यति इति अभिप्रायः पङ्क्तेः। इदानीं पुनः पश्यन्तु पङ्क्तिम्। उपसर्गेण एव धातोः आक्षेपे सिद्धे धातौ इति योगविभागेन, नाम पाणिना अत्र योगविभागद्वारा पुनः वृद्धिः ज्ञाप्यते अतिरिक्तधातौ इति वचनं पठित्वा इत्यर्थः। धातौ इति योगविभागेन पुनर्वृद्धिविधानार्थं, नाम पुनः वृद्धिः भवतु इति एतदर्थम्। इदानीम् एतावतापि अस्माकं मनस्सु एषा शङ्का तु स्यादेव यत् भोः कुतः एषा पुनः वृद्धिः, तदेव पृच्छति अग्रे व्याख्याता पृच्छति। पश्यन्तु किमर्थमिदं पुनर्वृद्धिविधानम्, इदं पुनः वृद्धिविधानं कुतः कर्तव्यं, का वा अपेक्षा इत्यत आह अत आह किमाह। पश्यन्तु तेनेति इति। तेनेति नाम तेन, तेन इदं पुनः वृद्धिविधानं, तेन इदं पुनः वृद्धिविधानं कुतः कर्तव्यं, का वा अपेक्षा इत्यत आह अत आह किमाह। पश्यन्तु तेनेति इति। तेनेति नाम तेन, तेन इदं पुनः वृद्धिविधानं कुतः कर्तव्यं, का वा अपेक्षा इत्यत आह अत आह किमाह। पश्यन्तु तेनेति इति।
मूले पश्यन्तु तेनेति तेन ऋत्यकः इति पाक्षिकोऽपि प्रकृतिभावोऽत्र न भवति। तेन तेन अर्थात् केन पुनर्विधानेन इति नाम अस्याः वृद्धेः उपसर्गाद् वृधातौ अस्याः वृद्धेः पुनर्विधानसामर्थ्यात् ऋत्यकः इति एकं सूत्रमग्रे पठिष्यते। ऋतिपरे अकः प्राग्वत् इति तस्य सूत्रार्थः। नाम ऋतिपरे अकः तत्र प्रकृतिभावं प्राप्नुवन्ति इति इति पाक्षिकोऽपि प्रकृतिभावः अत्र न भवति इत्युच्यते। एवं खलु न भवति इति इत्यस्य व्याख्यानं कथयति अग्रे। परोऽपि प्रकृतिभावः पुनर्विधानसामर्थ्यात् बाध्यते इत्यर्थः। उपसर्गाद्वृधातौ इति पूर्वशास्त्रं सपादसप्ताध्याय्यां, ऋत्यकः इति प्रकृतिभावः परशास्त्रम्। एवं खलु अतः पूर्वापेक्षया परशास्त्रस्य बलीयस्त्वं भवति इति वयं जानीमः। एवं किल। तेन ऋतिपरे अकः नाम तेन किमुच्यते नाम ऋकारः यदा परतः भवति ततः पूर्वम् अकप्रत्याहारस्थः कश्चन वर्णः यदि भवति सः प्रकृतिभावं प्राप्नोति इत्युच्यते। तस्य उदाहरणं भवति यथा ब्रह्मा ऋषिः। एवं किल। ब्रह्मर्षिः इति सन्धिरपि भवति। ब्रह्मा ऋषिः इत्यपि उच्यते। तद्वत् प्रकृते अपि उपऋच्छति अथवा प्रऋच्छति इत्यत्र पक्षे इत्यत्र वृद्धिस्तु भविष्यत्येव, परन्तु पक्षे ऋत्यकः इत्यनेन प्रकृतिभावोऽपि स्यात्। प्रकृतिभावो नाम सन्धेरभावः, सन्धेः कार्याभावः, सन्धिर्न भवति इति। एवं खलु। स च सन्धेः अभावः उपार्च्छति प्रार्च्छति इत्यत्र नापेक्षितः। उपऋच्छति प्रऋच्छति ब्रह्मा ऋषि इतिवत् उपऋच्छति प्रऋच्छति इति नापेक्षितः। उपार्च्छति प्रार्च्छति इति प्रयोगद्वयमेव अपेक्षितम्। एवं किल। अतः प्रकृते नाम उपऋच्छति उपऋच्छति प्रऋच्छति इत्यत्र इति अनिष्टः प्रयोगः न स्यात्। केन वैकल्पिकेन ऋत्यकः इत्यनेन सूत्रेण प्रकृतिभावस्य सम्प्राप्त्या। अतः पाक्षिकः प्रकृतिभावः, पाक्षिकः नाम विकल्पे पक्षद्वयं भवति खलु, न वेति विभाषा इत्यत्र पठितमेव। तत्र एकस्मिन् पक्षे यः प्रकृतिभावो भवति तं पाक्षिकमपि प्रकृतिभावं यथा प्रबाध्य सर्वात्मना वृद्धिरेव स्यात्। तदर्थं पुनः वृद्धिः अत्र धातौ इति अतिरिक्तवचनेन ज्ञापिता भवति सूत्रकारेण इति सूत्रकारस्य हृदयं वर्तते। एवं खलु। अतः एव तेन धातौ इति अतिरिक्तं वचनम् अत्र पठितम्। यद्यपि सत्यम्, इतः पूर्वम् एतावत्पर्यन्तम् अस्माभिः यद्यत् पठितं श्रुतं पूर्वपक्षः यः उपस्थापितः यद्भोः धातौ इति ग्रहणं कुतः, तद्विनापि उपसर्गेणैव धातौ इत्यस्य आक्षेपात् अर्थः लभ्यते खलु। अतः धातौ इति ग्रहणं तु सर्वथा न क्रियते चेदपि चलति खलु, परन्तु अतीव सूक्ष्मेक्षिका सूत्रकारस्य इति कथयति महाभाष्यकारः। महता श्रमेण सूत्राणि प्रणयति स्म प्राङ्मुखः दर्भपवित्रपाणिः सन्, तत्राशक्यं वर्णेनाप्यनर्थकेन भाव्यं किं पुनरीयता सूत्रेण भोः। एकः वर्णोऽपि तत्र अनर्थकः नास्ति सूत्रकारस्य, सूत्रमेव व्यर्थम् अथवा सूत्रस्य कश्चन एकदेशः किमपि पदं वा व्यर्थं जायेत इति तु भवितुमेव नार्हति भोः। अतः अतिरिक्तवचनेन लाघवेन पुनर्वृद्धिः अत्र विहिता वर्तते, परन्तु तादृशं ऋषेः हृदयम् अवगन्तुं कश्चन ऋषिरेव समर्थः भवति।
स च ऋषिः अस्माकं कृते भाष्यादिग्रन्थमाध्यमेन पतञ्जलिवर्यः एतादृशान् सिद्धान्तान् सरलीकृत्य बोधयति। तत्रापि भाष्यस्थान् सिद्धान्तान् क्रोडीकृत्य एते ग्रन्थकाराः काशिकाकारादयः कौमुदिकारादयो वा अस्माकं कृते बोधयन्ति इति तत्र उक्तं। परोऽपि प्रकृतिभावः विधानसामर्थ्यात् बाध्यते इत्यर्थः। एतावान् विशेषः एतत् सूत्रगतः वर्तते। एवञ्च एकचत्वारिंशः पाठः अत्रैव अस्माभिः अत्सन्धिप्रकरणस्य उपसंह्रियते। अत्रैव मङ्गलं मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः।